ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಭೋಪ್ರಿಯಾಃ ಸಂಸ್ಕೃತಾನುರಾಗಿಣಃ ಸುಸಂಸ್ಕೃತಬಾಲಾಃ ಶ್ರದ್ಧಾಲವಃ ಅದ್ಯ ಪರಿಪ್ರಶ್ನೇನ ಭಾಷಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಸಂಧಿಪ್ರಕರಣವಿಷಯೇ ಕಿಂಚಿತ್ ಜಾನೀಮಃ. ಯಥಾ ಪೂರ್ವಂ 20 ಪ್ರಶ್ನಾನ್ ಪೃಚ್ಛಾಮಿ, ತೇಷಾಂ ಉತ್ತರಾಣಿ ಲೇಖಿತುಂ ಪತ್ರಂ ವಾ ಪುಸ್ತಕಂ ವಾ ಗೃಹೀತ್ವಾ ಸಿದ್ಧಾಃ ಭವತಃ. ಆರಂಭಸ್ತರೀಯಾಃ ಯೇ ಭವಂತಿ ತೇಷಾಂ ಆನುಕೂಲ್ಯಾಯ ಇದಂ ನಿರ್ಮಿತಮಸ್ತಿ. ಅಸ್ತು, ಕುತೋ ವಿಳಂಬಃ. ಹಾರ್ದಂ ಸ್ವಾಗತಂ, ಶುಭಮಸ್ತು ಚ. ಅತ್ರ ವಿದ್ಯತೆ ಅಯಂ ಪ್ರಥಮಃ ಪ್ರಶ್ನಃ. ಮಧ್ವರಿಃ ಅತ್ರ ಸಂಧಿ ವಿಭಾಗಃ ಕಥಂ ಭವೇತ್ ಇತಿ. ಅತ್ರ ಸಂತಿ ಚತ್ವಾರಃ ವಿಕಲ್ಪಾಃ. ಅ ಮಧು ವರಿಃ, ಇ ಮಧ್ವ ಅರಿಃ, ಉ ಮಧು ಅರಿಃ, ಋ ಮಧು ವಾರಿಃ. ಏತೇಷು ಚತುರ್ಷು ವಿಕಲ್ಪೇಷು ಕಿಂ ಭವೇತ್? ಮಧ್ವರಿಃ ಇತ್ಯಸ್ಯ ಸಂಧಿ ವಿಭಾಗಃ ಕಥಂ ಭವೇತ್ ಇತಿ ಭವಂತಃ ಸಾಧೂತ್ತರಂ ಚಿತ್ವಾ ಸಿದ್ಧಾಃ ಸಂತಿ ಇತಿ ಭಾವಯಾಮಿ. ಉತ್ತರಂ ಪ್ರಾಪ್ತಂ ಇತಿ. ಅಸ್ತು, ಇದಾನಿಂ ಪಶ್ಯತ ಸಾಧೂತ್ತರಂ ಅತ್ರ ವಿದ್ಯತೆ. ಉ ವಿಕಲ್ಪೆ ಮಧು ಅರಿಃ ಮಧ್ವರಿಃ ತತ್ರ ಯಣ್ ಸಂಧಿಃ अस्ति. ದ್ವಿತೀಯಃ ಪ್ರಶ್ನಃ. ಮಾತುರಿಚ್ಛಾ ಅತ್ರ ವಿಸರ್ಗಸ್ಯ ಸ್ಥಾನೆ ಕಃ ಆದೇಶಃ ಭವೇತ್? ಮಾತುರಿಚ್ಛಾ ಇತ್ಯತ್ರ ಸಂಧಿಃ अस्ति. ತತ್ರ ವಿಸರ್ಗಸ್ಯ ಸ್ಥಾನೆ ಕಃ ಆದೇಶಃ ಭವೇತ್ ಇತಿ ಸಾಧೂತ್ತರಂ ಚಿನುತ. ಅ ರೇಫಃ, ಇ ಇ, ಉ ಉ, ಋ ಲೋಪಃ. ಮಾತುರಿಚ್ಛಾ ಇತ್ಯತ್ರ ಆದೇಶಃ ಕಃ ಇತಿ ಮಮ ಪ್ರಶ್ನಃ. ಚಿಂತನ ಸಮಯಃ ಯಃ 20 ಕ್ಷಣಾತ್ಮಕಃ ದತ್ತಃ ಆಸೀತ್ ಸ ಚ ಸಮಾಪ್ತಃ. ಅತ್ರ ವಿದ್ಯತೆ ಸಾಧೂತ್ತರಂ ಅ ರೇಫಃ. ಮಾತುಃ ಇಚ್ಛಾ ಇತ್ಯತ್ರ ವಿಸರ್ಗಸ್ಯ ಸ್ಥಾನೆ ಋ ಇತಿ ರೇಫಃ ಆಗಚ್ಚತಿ. ತೃತೀಯಃ ಪ್ರಶ್ನಃ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಶತ್ರೌ ಅಸ್ಯ ಏತಯೋಃ ಯೋಜನೇನ ಸಂಧಿಪದಂ ಕಥಂ ಭವೇತ್ ಇತಿ ಮಮ ಪ್ರಶ್ನಃ. ಶತ್ರೌ ಅಸ್ಯ ಇತಿ ವಿಭಾಗಃ, ತತ್ರ ಯೋಜನಂ ಕಥಂ? ಅ ಶತ್ರೋಸ್ಯ, ಇ ಶತ್ರಾವಸ್ಯ, ಉ ಶತ್ರವಸ್ಯ, ಋ ಶತ್ರಾಸ್ಯ. एवं चत्वारः विकल्पाः सन्ति. साधूत्तरं किं भवेत् इति चिन्तयित्वा सिद्धाः सर्वेपि उत्तरं लिखितवन्तः खलु? अस्तु, इदानीम् अहं दर्शयामि साधूत्तरम्. अत्र विद्यते इ शत्रावस्य. शत्रौ अस्य इत्यत्र औकारस्य स्थाने वान्तादेशः भवति. आव् इति वान्तादेशः भवति. अस्तु, चतुर्थः प्रश्नः युष्माकं पुरतः. बालस्तिष्ठति अत्र विसर्गस्य स्थाने एषः आदेशः अस्ति. बालस्तिष्ठति इति संधिपदे आदेशः कः इति मम प्रश्नः. अ रेफः, इ तकारः, उ इकारः, ऋ सकारः. एतेषु चतुर्षु विकल्पेषु किं भवेत् साधूत्तरम् इति चित्वा सिद्धाः भवन्तु. अस्तु, समयः अतीतः. पश्यामः. साधूत्तरं ऋ सकारः. बालः तिष्ठति इत्यत्र विसर्गस्य स्थाने सकारादेशः भवति. पञ्चमः प्रश्नः अत्र विद्यते. विद्यार्जनम् अत्र संधिविभागः एवं भवेत्. कथं भवेत् इति विकल्पेषु साधूत्तरं चिनुत. अ विद्याः जनम्, इ विद्या अर्जनम्, उ विधि अर्जनम्, ऋ विद्यार्जनम्. एतेषु साधूत्तरं किम् इति मम प्रश्नः. अस्तु, समयः अतीतः. पश्यत इदानीं साधूत्तरम् इ विद्या अर्जनम्. विद्यार्जनम् इत्यत्र दीर्घसन्धिः अथवा सवर्ण दीर्घसन्धिः भवति. तत्र विद्या
अर्जनम् इति विभागः भवेत्। अस्तु, षष्ठः प्रश्नः। अत्र सिद्धाः भवता प्रश्नः आगतः, वधूः एषा इत्यत्र सन्धिपदं कथं भवेत्, सन्धियोजनं कथम् इति मम प्रश्नः। चत्वारः विकल्पाः आगताः। अविकल्पे वधुरेषा इत्यस्ति, इ विकल्पे वध्वेषा इत्यस्ति, उ विकल्पे वधूर्षा इत्यस्ति, ऋ विकल्पे वधूरेषा। अस्तु, सन्धिपदं कथं भवेत् इति भवन्तः चिन्तितवन्तः प्रायः सर्वेपि। उत्तरं पश्यत, साधु उत्तरमस्ति वधूरेषा इति ऋ विकल्पे वधूः एषा विसर्गस्य रेफादेशः भवेत्, तदा वधूरेषा इति भवति। सप्तमः प्रश्नः, असावपि अत्र सन्धिविभागः कथं भवेत्। सन्धिविभागः एवं भवेत्, कथम्? अ अस आवपि, इ असाव अपि, उ असौ अपि, ऋ असो अपि। साधु उत्तरं किम्? असावपि इत्यत्र सन्धिविभागः कथम्? समयः अतीतः, पश्यामः। साधु उत्तरम् उ असौ अपि। अत्रापि पुनः वान्तादेशः अस्ति, आव् इति आदेशः अस्ति। औ इत्यस्य अक्षरस्य स्थाने आव् आदेशः भवति। एवं स्मर्तव्यं, यान्तवान्तादेशः अथवा अयवायावादेशसन्धिः इत्यस्ति अच्सन्धिषु अन्यतमः प्रकारः। अस्तु, अष्टमः प्रश्नः। अत्र षण्मुखः इति सन्धिपदे आदेशवर्णः कः? षण्मुखः इति सन्धिपदे आदेशवर्णः कः इति मम प्रश्नः। अ न इ म उ उ ऋ ट। सम्यक् विचिन्त्य उत्तरं लिखत। उत्तरं सम्यक् भवेत्, शुद्धं भवेत्, तथा लिखत। अस्तु, चिन्तनकालः अतीतः। इदानीं पश्यत, अत्र अस्ति उत्तरम् अ न। षण्मुखः इत्यत्र आदेशवर्णः अस्ति। षट् मुखः इति सन्धिविभागः, तत्र टकारस्य स्थाने नकारः आगच्छति, अनुनासिकसन्धिः इति प्रकारः। अस्तु, इदानीम् अत्र भवति नवमः प्रश्नः। सूक्तिरियम् इत्यस्य सन्धिविभागे परवर्णः अयं भवेत्। सूक्तिरियम् इति सन्धिपदमस्ति, तस्य विभागं यत्र कुर्मः तत्र परवर्णः कः इति मम प्रश्नः। अ क्ति इ ऋ उ विसर्गः ऋ इ, एतेषु परवर्णः कः भवेत्? पश्यामः। साधु उत्तरं किमिति? ऋ इ। सूक्तिरियम् इति सन्धिपदं यदि वयं विभागं कुर्मः तदा सूक्तिः इयम् इति भवति। अत्र सूक्तिः विसर्गः पूर्ववर्णस्थाने अस्ति, परवर्णस्थाने इयम् इत्यत्र इ वर्णः अस्ति, सः एव परवर्णः अस्ति। अस्तु, केचन साधु उत्तरं प्राप्तवन्तः इति भावयामि। पुनः प्रयत्नं कुर्वन्तु। अग्रिमे प्रश्ने प्रश्नः तु अत्र आगतः, दशमः प्रश्नः। प्रकृत्यैव अत्र सन्धिविभागः एवं भवेत्। कथं भवेत्? चिन्तनं कुर्वन्तु। साहाय्यार्थं चत्वारः सन्ति विकल्पाः। अत्र अप्रकृति एव, इ प्रकृत्या एव, उ प्रकृतिः एव, ऋ प्रकृत्या इव। सम्यक् विचिन्त्य उत्तरं लिखन्तु। लेखित्वा सिद्धाः भवन्तु। चिन्तनकालः अपि दत्तः, स च अतीतः। इदानीं पश्यामः साधु उत्तरं। प्रकृत्यैव अत्र सन्धिविभागः इ विकल्पे प्रकृत्या एव अस्ति खलु, तथा भवेत्। प्रकृत्या इकारान्तः स्त्रीलिङ्गः प्रकृतिशब्दः तृतीया विभक्तौ प्रकृत्या इति भवति एव। किमर्थम् इत्युक्ते अत्र ऐ आदेशः अस्ति, स च वृद्धिसन्धिः अस्ति। वृद्धिसन्धौ
पूर्ववर्णः अ अथवा आ भवेत्, परवर्णः ए ऐ ओ औ एतानि अक्षराणि भवन्ति। अस्तु, एकादशः प्रश्नः अत्र विद्यते। निर्गुणः च सन्धिपदं कथं भवेत्? अत्र निर्गुणः च एतयोः योजनेन सन्धिपदं कथं भवेत्? अ निर्गुणर्च, इ निर्गुणो च, उ निर्गुणश्च, ऋ निर्गुण च। एतेषु साधूत्तरं किं? चत्वारः सन्ति विकल्पाः। साधूत्तरं प्राप्तम् इति अहं भावयामि। उ निर्गुणश्च इति शुद्धं साधु उत्तरमस्ति। निर्गुणः च इत्यत्र विसर्गसन्धिः अस्ति, तत्र सकारादेशः भवति, अनन्तरं श्चुत्वसन्धिरपि भवति। निर्गुणश्च इति रूपं सिद्ध्यति। द्वादशः प्रश्नः युष्माकं पुरतः अत्र विद्यते। अत्र विजातीयं पदं किम्? चत्वारि पदानि सन्ति, तेषु चतुर्षु पदेषु एकं पदं समूहेतरमस्ति, विजातीयमस्ति, तत् पदं किम् इति मम प्रश्नः। अ गुर्वाज्ञा, इ हरिरिति, उ एतैरपि, ऋ पितुर्गेः। अत्र किं भवेत्? साधु उत्तरम्। अस्तु, उत्तरं प्राप्तमिति भावयामि। अगुर्वाज्ञा इति विजातीयं पदम् अस्ति। किमर्थम् इत्युक्ते हरिः इति हरिरिति विसर्गसन्धिरेफादेशः, एतैः अपि एतैरपि विसर्गसन्धिको रेफादेशः, पितुः गेः पितुर्गेः रेफादेशः विसर्गसन्धि एव। गुर्वाज्ञा इत्यत्र गुरु आज्ञा यण् सन्धिः अस्ति, अतः एतस्य समूहस्य मध्ये एषः शब्दः न अन्तर्भवति, एतत् भवति विजातीयं पदम्। अस्तु, त्रयोदशः प्रश्नः युष्माकं पुरतः। वितराम्यहम् इत्यस्य सन्धिविभागे पूर्ववर्णः अयं भवेत्। पूर्ववर्णः कः भवेत् इति मम प्रश्नः। वितराम्यहम् इति सन्धिपदम्। विकल्पाः एवं सन्ति। अ इ उ म ऋ य। एतेषु चतुर्षु वर्णेषु कः वर्णः पूर्ववर्णः भवेत् वितराम्यहम् इति सन्धिपदे? सन्धिविभागं कुर्मः चेत् ज्ञायते। अस्तु, पश्यामः। उत्तरम् इ इति पूर्ववर्णः भवति। वितराम्यहम् इत्यस्य सन्धिविभागः एवं भवति। वितरामि अहं यण् सन्धेः विभागः। अत्र वितरामि इत्यत्र अन्तिमम् अक्षरं भवति इ। तदेव अक्षरं भवति पूर्ववर्णस्थाने, अतः पूर्ववर्णः अस्ति इ। चतुर्दशः प्रश्नः अत्र अयं। सूर्यः इति इत्यत्र सन्धियोजनं कथं? सन्धिपदं कथं भवेत् इति मम प्रश्नः। अ सूर्येति, इ सूर्यरिति, उ सूर्य इति, ऋ सूर्यो इति। सम्यक् चिन्तनं कुर्वन्तु, उत्तरं लिखन्तु, अनन्तरं मां कृपया सूचयन्तु। अस्तु, अत्र विद्यते साधु उत्तरम् उ सूर्य इति। सूर्यः इति इत्यत्र विसर्गस्य लोपः भवति। यदा विसर्गस्य लोपः भवति तदा सूर्य इति रूपं सिद्ध्यति। विसर्गलोपानन्तरं पुनः अन्ये सन्धयः नागच्छन्ति, विशेषतः अच्सन्धयादयः तत्र नागच्छन्ति। पुनः सन्धियोजनं वयं न कुर्मः, सूर्य इति इत्येव उपयोगं कुर्मः। पञ्चदशः प्रश्नः इदानीम् अत्र विद्यते। तावदेनम् अत्र सन्धिविभागः एवं भवेत्। कथं भवेत्? तावदेनम् इति पदे सन्धेः विभागः भवेत्। कथं विभागं कुर्वन्ति? पश्यत। अ तानत् देनम्, इ तावता एनम्, उ तावदा इनम्, ऋ तावत् एनम्। एवं चतुरः विकल्पान् अहम् अपठम्। भवन्तः साधु उत्तरं लिखन्तु, सिद्धाः भवन्तु च। अस्तु, अत्र विद्यते साधु उत्तरं ऋ तावत् एनं तावदेनं। चष्वसन्धिः अत्र भवति।
षोडशः प्रश्नः युष्माकं पुरतः त्वं चिन्तय अत्र अनुस्वारस्य स्थाने अयम् आदेशः भवति। मम प्रश्नः एवमस्ति, त्वं चिन्तय, एतयोः पदयोः योजनं कुर्वन्तु, सन्धिकार्यं कुर्वन्तु, तदा अनुस्वारस्य स्थाने कः आदेशः भवति चिन्तयन्तु। अ ञ इ म उ ङ ऋ न, अत्र अनुस्वारस्य स्थाने कः वर्णः भवेत्, आदेशः कः भवेत्? अस्तु, अत्र विद्यते साधु उत्तरम् अ ञ, त्वं चिन्तय, त्वं चिन्तय, यतः अनुस्वारस्य ययि परसवर्णः इति परसवर्णसन्धिः भवति, तत्र चवर्गस्य पञ्चमाक्षरं भवति अनुनासिकाक्षरं ञ, अनुस्वारस्य स्थाने अनुनासिकाक्षरं वयं लिखामः, त्वं चिन्तय इति भवति। अस्तु, सप्तदशः प्रश्नः युष्माकं पुरतः यन्मङ्गलम् इत्यस्य सन्धिविभागे परवर्णः अयं भवेत्। यन्मङ्गलम् इति सन्धिपदं, सन्धिः अस्ति, तत्र विभागं कुर्मः, तत्र परवर्णः कः भवेत्? अ त इ म उ ङ ऋ न, परवर्णः कः? अवश्यं प्राप्तं स्यात् उत्तरं। पश्यामः, अहं दर्शयामि अत्र साधु उत्तरम् इ म, यत् मङ्गलम् इति अनुनासिकसन्धेः विभागः भवति। यत् मङ्गलं, तकारस्य स्थाने नकारः आदेशरूपेण भवति, किन्तु परवर्णः भवति मकारः, यत् मङ्गलम् इति। अस्तु, उत्तरं ज्ञातम्। इदानीं पश्यामः अष्टादशं प्रश्नं। वागीशः, अत्र सन्धिविभागः एवं भवेत्। एवं बहु सुलभः प्रश्नः अत्र अस्ति। वागीशः इत्यत्र सन्धिविभजनं भवन्तः कथं कुर्वन्ति? अस्तु, अ वाक् ईशः, इ वाक् गीशः, उ वागी ईशः, ऋ वागी ईशः। अत्र साधु उत्तरं किं भवेत्? प्रायः उत्तरं प्राप्तं, तथापि पश्यन्तु अत्र किम् उत्तरं युष्माकम् उत्तरं साधु अस्ति वा न वा इति भवन्तः चिन्तयन्तु। वाक् ईशः इति सन्धिविभागः भवेत्। जष्ट्वसन्धेः नियमानुसारम् अत्र ककारस्य स्थाने गकारः आगच्छति, जश्वर्णः, अतः जष्ट्वसन्धिः। अस्तु, अग्रे गच्छामः। नवदशः प्रश्नः अत्र वर्तते। अत्र विजातीयं पदं किम् इति प्रश्नः। चत्वारः विकल्पाः सन्ति। चतुर्षु विकल्पेषु एकैकं पदमस्ति खलु, तत्र किं पदं समूहेतरं भवति अथवा विजातीयं भवति, एतस्मिन् समूहे न अन्तर्भवति इति भवन्तः चिन्तयन्तु। अ इतीति, उ गुरूपदेशः, उ राजाज्ञा, ऋ वधूरपि। अस्तु, साधु उत्तरं दर्शयामि। ऋ वधूरपि। किमर्थम् इत्युक्ते इतीति इत्यत्र दीर्घसन्धिः अस्ति, गुरूपदेशः, गुरु उपदेशः दीर्घसन्धिः, पुनः राजा आज्ञा, राजाज्ञा इत्यत्रापि दीर्घसन्धिः, वधूः अपि इत्यत्र दीर्घसन्धिः नास्ति, विसर्गसन्धिः, रेफादेशः अस्ति, अतः स च अत्र समूहेन अन्तर्भवति। अन्तिमः 20तमः प्रश्नः अत्र वर्तते। सन्धौ विसर्गानन्तरं कर्कशव्यञ्जनं भवति चेत् विसर्गस्य स्थाने एषः आदेशः भवति। विसर्गसन्धिप्रकारे विसर्गानन्तरं यदि कर्कशव्यञ्जनं भवति, विसर्गस्य स्थाने कः आदेशः भवति इति मम प्रश्नः। अ उ इ रेफः, उ स ऋ लोपः, एतेषु उकारादेशः भवति वा, रेफादेशः भवति वा, सकारादेशः भवति वा, लोपादेशः भवति वा इति भवन्तः विचिन्त्य उत्तरं लिखन्तु। अत्र विद्यते साधु उत्तरम् उ सकारादेशः। विसर्गानन्तरं यत्र कुत्रापि कर्कशव्यञ्जनं भवति चेत् तत्र सकारादेशः भवेत्। नमः ते, नमस्ते। किन्तु क ख प फ वर्णाः यत्र भवन्ति तत्र
आदेशः सकारादेशः न भवति, जिह्वामूलीयः उपध्मानीयः इति प्रकारः भवति। अस्तु, भवन्तः विसर्गसन्धि इति यत् वीडियो मया निर्मितमस्ति तत् पश्यन्तु, तदा सम्यक् अर्थः ज्ञायते। अस्तु, अद्य सन्धिविचारान् वयं किञ्चित् ज्ञातवन्तः। भवन्तः कति अङ्कान् प्राप्तवन्तः इति मां कृपया सूचयन्तु। युष्माकम् उत्साहः अधिकः वर्तते, अहं जानामि। ये प्रतिस्पन्दद्वारा कमेण्ट् द्वारा उत्तराणि सूचयन्ति, अङ्कान् सूचयन्ति, तेभ्यः धन्यवादाः। सर्वेभ्यः अपि धन्यवादाः। शुभमस्तु, पुनः मिलामः।